श्रीगुरुभ्यो नमः। हरिः ओम्। ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयम् अष्टादशं दशकं पृथुचरितवर्णनम्। जातस्य ध्रुवकुल एव तुङ्गकीर्तेः अङ्गस्य व्यजनिसुतः सवेन नामा तद्दोषव्यधितमतिः स राजवर्यः त्वत्पादे निहितमनावनङ्गतोऽभूत् पापोऽपि क्षितिततलपालनाय वेनः पौराद्यैरुपनिहितः कठोरवीर्यः सर्वेभ्यो निजबलमेव सम्प्रशंसन् भूचक्रे तव यजनान्ययन्यरौत्सीत् सम्प्राप्ते हितकथनाय तापसौघे मत्तोऽन्यो भुवनपतिर्न कश्चनेति त्वन्निन्दावचनपरो मुनीश्वरैस्तैः शापाग्नौ शलभदशामनायिवेनः तन्नाशात् खलजनभीरुकैर्मुनीन्द्रैः तन्मात्रा चिरपरिरक्षिते तदङ्गे त्यक्ताघे परिमथिता दण्डाद् दोर्दण्डे परिमथिते त्वमाविरासीः विख्यातः पृथुरिति तापसोपदिष्टैः सूताद्यैः परिणुतभावि भूरिवीर्यः वेनार्त्या कबलितसम्पदन् धरित्रीम् धनुषा समामकार्षीः भूयस्तान्निजकुलमुख्यवत्सयुक्तैः देवाद्यैः समुचितचारुभाजनेषु अन्नादीन्यभिलषितानि यानि तानि स्वच्छन्दं सुरभितनूमदूहस्त्वम् आत्मानं यजति मघैस्त्वयि त्रिधामन् आरब्धे शततमवाजिमेधयागे स्पर्धालुष्यतमघ एत्यनीचवेषः हृत्वाश्वन्तव तनयात् पराजितोऽभूत् देवेन्द्रं मुहुरिति वाजिनं हरन्तं वह्नौ तं मुनिवरमण्डले जुहूषौ रुन्धाने कमलभवे क्रतो समाप्तौ साक्षात् त्वं मधुरिपु मैक्षधा स्वयं स्वम् तद्दत्तं वरमुपलभ्य भक्तिमेकां गङ्गान्ते विहितपदः कदाभिदेव सत्रस्थं मुनिनिवहं हितानि शंसन् ऐक्षिष्ठासनकमुघान् मुनीन् पुरस्तात् विज्ञानं सनकमुघोदितं न दधानः स्वात्मानं स्वयमगमो वनान्तसेवी तत्तादृक्पृथुवपुरीश सत्वरं मे रोगौघं प्रशमय वातहे गवासिन् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते। अथ अष्टादशं दशकं ऋतुचरितवर्णनम्। जातस्य ध्रुवकुल एव तुङ्गकीर्तेः
अङ्गस्य व्यजनिसुतः स वेन नामा तद्दोषव्यतितमतिः स राजवर्यः त्वत्पादे विहितमनावनङ्गतोऽभूत् पापोऽपि क्षितितलपालनाय वेनः पौराद्यैरुपनिहितः कठोरवीर्यः सर्वेभ्यो निजबलमेव सम्प्रशंसन् भूचक्रे तव यजनान् ययन्यरौत्सीत् सम्प्राप्ते हितकथनाय तापसौघे मत्तोऽन्यो भुवनपतिर्न कश्चनेति त्वन्निन्दावचनपरो मुनीश्वरैस्तैः शापाग्नौ शलभदसामना इवेनः तन्नाशात् खलजनभीरुकैर्मुनीन्द्रैः तन्मात्रा चिरपरिरक्षिते तदङ्गे त्यक्ताघे परिमतितादथोरुदण्डात् दोर्दण्डे परिमतिते त्वमाविरासीः विख्यातः पृतुरिति तापसोपदिष्टैः सूताद्यैः परिणुत भावि भूरिवीर्यः वेनार्त्या कबलितसम्पदन्दरित्री आक्रान्तान् निजधनुषा समामकार्षीः भूयस्तान् निजकुलमुख्य वत्सयुक्तैः देवाद्यैः समुचितचारु भाजनेषु अन्नादीन्यभिलषितानि यानि तानि स्वच्छन्दं सुरभितनूमधूदुहस्त्वम् आत्मानै यजति मकैस्त्वयि त्रिधामन् आरब्धे शततमवाजि मेधयागे स्पर्धालुः शतमक एत्यनीचवेषः हृत्वाश्वन्तव तनयात् पराजितोऽभूत् देवेन्द्रं मुहुरिति वाजिनं हरन्तम् वह्नौतं मुनिवरमण्डले जुघोषौ रुन्धाने कमलभवे क्रतोः समाप्तौ साक्षात् त्वं मदिरिपुमैक्षदास्त्वयं स्वम् तद्दत्तौ वरमुपलभ्य भक्तिमेकां गङ्गान्ते विहितपथः कदापि देव सत्रस्तं मुनिनिवहं हितानि संशन् ऐच्छिष्टासनकमुखान् मुनीन् पुरस्तात् विज्ञानं सनकमुखोदिदन् दधानः स्वात्मानं स्वयमगमो वनान्तसेवी तद्दादृक्पृथुवपुरीश सत्वरं मे रोगौघं प्रशमय वातगेहवासिन् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ एकोनविंशं दशकम् अथ अष्टादशं दशकं पृथुचरितवर्णनम् जातस्य ध्रुवकुल एव तुङ्गकीर्तेः अङ्गस्य व्यजनिसुतः सवेन नामा तद्दोषौ व्यथितमतिः स राजवर्यः त्वत्पादे विहितमनावनङ्गतोऽभूत् पापोऽपि क्षितितलपालनाय वेनः पौराध्यैरुपनिहितः कठोरवीर्यः सर्वेभ्यो निजबलमेव सम्प्रशंसन् भूचक्रे तव यजनान्ययन्यरौसीत् सम्प्राप्ते हितकथनाय तापसौघे
मत्तोऽन्यो भुवनपतिर्कश्चनेति त्वन्निन्दावचनपरो मुनीश्वरैस्तैः शापाग्नौ शलभदशामनायि वेनः तन्नाशात् खलजन भीरुकैर्मुनीन्द्रैः तन्मात्रा चिरपरिरक्षिते तदङ्गे त्यक्ताघे परिमथितादथोरुदण्डात् दोर्दण्डे परिमथिते त्वमाविरासीः विख्यातः पृथुरिति तापसोपदिष्टैः सूताध्यैः परिणुत भावि भूरि वीर्यः वेनार्त्या कबलितसम्पदन्धरित्रीम् आक्रान्तान् निजधनुषा समामकार्षीः भूयस्तान् निजकुलमुख्यवत्सयुक्तैः देवाद्यैः समुचित चारुभाजनेषु अन्नादीन्यभिलषितानि यानि तानि स्वच्छन्दं सुरभितनोद्मधुदुहस्त्वम् आत्मानैयजति मखैस्त्वरित्रिधामन् आरब्धे शततमवाजिमेधयागे स्पर्धालुशतमख एत्यनीचवेषः हृत्वाश्वन्तव तनयात् पराजितोऽभूत् देवेन्द्रं मुहुरिति वाजिनं हरन्तं वह्नौतं मुनिवरमण्डले जुहुषौ रुन्धाने कमलभवे क्रतोः समाप्तौ साक्षात् त्वं मधुरिपु मैक्षिथा स्वयं स्वं तद्दत्तौ वरमपुलभ्य भक्तिमेकां गङ्गान्ते विहितपदः कदापि देव सत्रस्थं मुनिवहं हितानि शंसन् ऐशिष्ठासनकमुखान् मुनीन् पुरस्तात् विज्ञानं सनकमुखोदितं दधानः स्वात्मानं स्वयमगमो वनान्तसेवी तत्तादृक् पृथुवपुरीश सत्वरं मे रोगौघं प्रशमय वातवेगेहवासिन् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते। अथ अष्टादशं दशकं पृथुचरितवर्णनम् जातस्य ध्रुवकुल एव तुङ्गकीर्तेः अङ्गस्य व्यजनिसुतः सवेन नाम तत्तोषौ व्यथितमतिः स राज्यवर्यः त्वत्पादे निहितमना वनं गतोऽभूत् पापोऽपिक्षितितलपालनाय वेनः पौराद्यैरुपनिहतः कठोरवीर्यः सर्वेभ्यो निजबलमेव सम्प्रशंसन् भूचक्रे तव यजनान्ययन्यरौत्सीत् सम्प्राप्ते हितकथनाय तापसौघे मत्तोऽन्यो भुवनपतिर्न कश्चनेति त्वन्निन्दावचनपरो मुनीश्वरैस्तैः शापाग्नौ शलभतशामनायि वेनः तन्नाशात् खलजनभिरुकैर्मुनीन्द्रैः तन्मात्रा चिरपरिरक्षिते तदङ्गे त्यक्ताघे परिमथिता दत्तोरुदण्डात् दोर्दण्डे परिमथिते त्वमाविरासीः विख्यातः पृथुरिति तापसोपदिष्टैः
सुतात्यै परिणुत भावि भूरि वीर्यः वेनात्या कबलित संबदन् धरित्रीम् आक्रान्तान् निज धनुषा समामकार्षीः भूयस्तान् निज कुल मुख्य वत्सयुक्तैः देवात्यै समुचित चारु भाजनेषु अन्नादीयन्यभिलषितानि यानि तानि स्वच्छन्दं सुरभितनु मधुतुहस्त्वम् आत्मानं यजति मखैस्त्वयि धृतामन् आरब्धे शततमवाजिमेधयागे स्पर्धालुशतमकयेत्य नीचवेषग कृत्वाश्वन्तव तनयात् पराजितोऽभूत् देवेन्द्रं मुहुरिति वाजिनं हरन्तं वह्नौ तं मुनिवरमण्डले जुहुषौ रुन्धान्ये कमलभवे क्रतोः समाप्तौ साक्षात् त्वं मधुरिपुमैक्षता स्वयं स्वं दत्तौ वरमुलभ्य भक्तिमेकां गङ्गान्ते विहितपदः कदापि देव शस्त्रस्थं मुनिनिवहं हितानि संशन् ऐच्छिष्टासनकमुखान् मुनीन् पुरस्तात् विज्ञानं सनकमुखोदितं दधानः स्वात्मानं स्वयमगमो वनान्तसेवी तत्तादृक्पृथुवपुरीश सत्वरं मे रोगौघं प्रशमय वातकेकवासिन् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते। अथ अष्टादशं दशकं पृथुचरितवर्णनम् जातस्य ध्रुवकुल एव तुङ्गकीर्तेः अङ्गस्य व्यजनिसुतः सवेन नाम तद्दोषव्यथितमतिः स राजवर्यः त्वत्पादे निहितमनावनं गतोऽभूत् पापोऽपि क्षितितलपालनाय वेनः पौराद्यैरुपनीतः कठोरवीर्यः सर्वेभ्यो निजबलमेव सम्प्रशंसन् भूचक्रे तव यजनान्ययन्यरौत्सीत् सम्प्राप्ते हितकथनाय तापसौघे मत्तोऽन्यो भुवनपतिर्न कश्चनेति त्वन्निन्दावचनपरो मुनीश्वरैस्तैः शापाग्नौ शलभदशामनायि वेनः तन्नाशात्खलजनभीरुकैर्मुनीन्द्रैः तन्मात्रा चिरपरिरक्षिते तदङ्गे त्यक्ताघे परिमथितादथोरुदण्डात् दोर्दण्डे परिमथिते त्वमाविरासीः विख्यातः पृथिरिति तापसोपदिष्टैः सूताध्यैः परिणुतभावि भूरि वीर्यः वेनात्या कबलितसम्पदन् धरित्रीम् आक्रान्तान् निजधनुषा समामकार्षीः भूयस्तान् निजकुलमुख्यवत्सयुक्तैः देवाद्यैः समुचितचारुभाजनेषु अन्नादीन्यभिलषितानि यानि तानि स्वच्छन्दं सुरभितनु मम दूदुहस्त्वम् आत्मानै यजति मखैस्त्वयि त्रिधामन् आरब्धे शततमवाजिमेधयागे
स्पर्धालुश्चतमख एतनीचवेषः हृत्वाश्वन्तवतनयात् पराजितोऽभूत् देवेन्द्रं मुहुरिति वाजिनं हरन्तम् वह्नौतं मुनिवरमण्डले जुहूषौ रुन्धाने कमलभवे क्रतोः समाप्तौ साक्षात् त्वं मधुरिपुमैक्षथा स्वयं स्वम् तद्दत्तौ वरमुपलभ्य भक्तिमेकां गङ्गान्ते विहितपदः कदापि देव तत्रस्थं मुनिनिवहं हितानि शंसन् ऐक्षिष्ठासनकमुखान् मुनीन् पुरस्तात् विज्ञानं सनकमुखोदितं दधानः स्वात्मानं स्वयमगमो वनान्तसेवी तत्तादृक्पृथुवपुरीश सत्वरं मे रोगौघं प्रशमय वातगेहवासिन् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते। अथ अष्टादशं दशकं पृथुचरितवर्णनं जातस्य ध्रुवकुल एव तुङ्गकीर्तेः अङ्गस्य व्यजनिसुतः सवेन नामा यद्दोषव्यथितमतिः स राजवर्यः त्वत्पादे निहितमना वनङ्गतोऽभूत् पापोऽपि क्षितितलपालनाय वेनः पौराध्यैरुपनिहितः कठोरवीर्यः सर्वेभ्यो निजबलमेव सम्प्रशंसन् भूचक्रे तव यजनान्ययन्यरौसीत् सम्प्राप्ते हितकथनाय तापसौघे मत्तोऽन्यो भुवनपतिर्न कश्चनेति त्वन्निन्दावचनपरो मुनीश्वरैस्तैः शापाघ्नौ शलभदशामनायिवेन्नः तन्नाशात् खलजनभीरुकैर्मुनीन्द्रैः तन्मात्रा चिरपरिरक्षिते तदङ्ग्रे त्यक्ताघे परिमथितादथोरुदण्डात् दोर्दण्डे परिमथिते त्वमाविरासीः विख्याताः पृथुरिति तापसोपदिष्टैः सूताद्यैः परिणुतभाविभूरिवीर्यः वेनार्त्या कबलितसम्पदन्धरित्रीम् आक्रान्तान् निजधनुषा समामकार्षीः भूयस्तान् निजकुलमुख्यवत्सयुक्तैः देवाद्यैः समुचितचारुभाजनेषु अन्नादीन्यभिलषितानि यानि तानि स्वच्छन्दं सुरभितनुमधुदुहस्त्वम् आत्मानै यजति मखैस्त्वयि त्रिधामन् आरब्धे शततमवाजिमेधयागे स्पर्धोल्लुषतमख एत्य नीचवेषः हत्वाश्वन्तव तनयात् पराजितोऽभूत् देवेन्द्रं मुहुरिति वाजनं हरन्तं वह्नौतं मुनिवरमण्डले जुहूषौ रुन्धाने कमलभवे कृतोः समाप्तौ साक्षात् त्वं मधुरिपुमैक्षथा स्वयं स्वं तद्दत्तं वरमुपलभ्य भक्तिमेकां गङ्गान्ते विहितपदः कदापि देव सत्रस्थं मुनिनिवहं हितानि शंसन् ऐक्षिष्ठासनकमुखान् मुनीन् पुरस्तात् विज्ञानं सनकमुखोदितं दधानः स्वात्मानं स्वयमगमो वनान्तसेवी तत्तादृक्पृथुवपुरीश सत्वरं मे
रोगौघं प्रशमय वातगेहवासिन् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते